विद्यार्थिनः, यथा भाषाविज्ञानं नामके व्याख्याने अस्माभिः पूर्वं सूचितमासीत् यद् अग्रिमं व्याख्यानं दर्शनविषयकं भविष्यति, तदेव अद्य प्रस्तूयते। विषयस्मिन् येषां विदुषां ग्रन्थानां साहाय्यम् अस्माभिः गृहीतं ते सन्ति डॉक्टर श्रीनिवास शास्त्री महोदय, डॉक्टर द्विजेन्द्रनाथ शास्त्री महोदय, डॉक्टर श्रीकांत पांडे महोदय। पूर्वं तावत् एतेषां कार्तज्ञं निवेदयामि। अस्य व्याख्यानस्य दर्शनविषयकव्याख्यानस्य मुख्यबिन्दवः सन्ति। अस्मिन् व्याख्याने आदौ दर्शनशब्दस्य व्युत्पत्ति, तस्य अर्थः, उद्देश्यम्, उद्भवः कथं जाते इति विचारणा भविष्यति। अनन्तरं दर्शनसम्प्रदायः, तेषां भेदा, किं वर्गीकरणम्, अन्तः चक्रंस्य क्रमशः नास्तिकदर्शनानां सामान्यपरिचयः विधास्यते। दर्शनशब्दस्य व्युत्पत्ति अर्थश्च पाश्चात्यसाहित्ये प्रयुज्यमानस्य फिलोसफी पदस्य स्थाने भारतीयवाङ्मये दर्शनपदं प्रयुज्यते। दिशिर् प्रेक्षणे अनेन धातुना ल्युट् प्रत्यये कृते दर्शनपदस्य निष्पत्तिर्जायते। दृश्यते अनेन इति दर्शनं न केवलं चक्षुरिन्द्रियेण अपि तु तत्त्वस्य साक्षात्कारो दर्शनमिति कथ्यते। यथा आत्मदर्शन प्रभृति पदैः स्पष्टं भवति। अतः एव दर्शनं तस्मिन् विशिष्टे अर्थे प्रयुज्यते यत्र जीवनस्य जगतश्च विवेचनं क्रियते। दर्शन शब्दस्य पर्यायः तत्त्वविवेचनाय मीमांसापदस्य प्रयोगोऽपि प्राप्यते। यथा तैत्तिरीय उपनिषदि सैषा आनन्दस्य मीमांसा भवति। उत्सृज्यां नोत्सृज्यामिति मीमांसते ब्रह्मवादिनः। अस्मिन्नेव अर्थे आन्वीक्षिकी शब्दस्य प्रयोगोऽपि उपलभ्यते। सांख्यं योगो लोकायतं चेत्यान्वीक्षिकी। मनुस्मृतौ आत्मविद्या आन्वीक्षिकी नाम्ना उक्ता। साम्प्रतं दर्शनस्य उद्देश्यं विचार्यते। दर्शनं जीवनस्य व्याख्या विद्यते। जीवनं कथं सुखी भवेत् अस्य उपायोऽपि शिक्ष्यते। जीवनस्य सर्वैः पक्षैः सह दर्शनस्य सम्बन्धो वर्तते। मनोविज्ञानं, साधनामार्गः, तर्कशास्त्रं चेति सर्वाणि अभिन्नानि अङ्गानि भारतीयदर्शनस्य। शरीरविज्ञानस्य अपि दर्शनेन सम्बन्धो अस्ति। पातञ्जलदर्शनं तु यं नियमैः विशेषतश्च आसनप्राणायामैः पूर्वं शरीररक्षामेव महत्त्वं ददाति। सर्वेषां भारतीयदर्शनानां प्रधानतमः प्रतिपाद्यो अस्ति दुःखनिरोधः। तापत्रयेण दग्धं विश्वं वीक्ष्य दुःखस्य आत्यांतिक निवृत्त्यै येषाम् उपायानां प्रवर्तनं भारतीयैः मनीषिभिः कृतं तत् सर्वं दर्शनस्य महता नाम्ना ज्ञायते। भवेद्नाम बौद्धदर्शनं, सांख्यं, वेदान्तो वा सर्वाणि खलु दर्शनानि दुःखमयसंसारात् निवृत्तेरुपायं ज्ञापयन्ति। अतिभौतिकवादी दर्शनं चार्वाकोऽपि मानवजीवनस्य एकम् उद्देश्यं सुखभोगं घोषयित्वा प्रकारान्तरेण दुःखनिवृत्तिमेव उद्घोषयति। प्रायशः सर्वेपि विद्वांसः संशयेन जिज्ञासया वा दर्शनस्य उद्भवं स्वीकुर्वन्ति। धर्मजिज्ञासा, ब्रह्मजिज्ञासा च दर्शनैः प्रतिपाद्यरूपेण स्वीकृते। यथा अथातो ब्रह्मजिज्ञासा इत्यनेन वेदान्तस्य, अथातो धर्मजिज्ञासा इत्यनेन मीमांसायाः प्रारम्भः। दर्शनस्य उद्भवे कदा कुत्र च अभवत् इति निश्चयेन वक्तुं न सुकरं खलु। भारतीयदर्शनविषये विदुषां मतमस्ति यद् ऋग्वेदे दार्शनिकप्रवृत्तेः बीजानि उपलभ्यन्ते। तत्र नासदीयसूक्ते, पुरुषसूक्ते च सृष्टि उत्पत्तिविषयकाः विविधाः प्रश्नाः प्राप्यन्ते। यथा ब्राह्मणग्रन्थानां कर्मकाण्डविषयकवाक्यानां सङ्गतीकरणाय पूर्वमीमांसादर्शनस्य उद्भवो जातः, तथैव उपनिषत्सिद्धान्तानां व्यवस्थितव्याख्याकरणाय वेदान्तदर्शनम् उद्भूतम्। उपनिषदेव साङ्ख्ययोगयोः अपि आधारभूता इति मनीषिणां मतं। विदुषां मते न्याय, वैशेषिक, चार्वाक, बौद्ध, जैनदर्शनानि अपि उपनिषदां विचारपरम्परया अनुप्राणितानि सन्ति। भारतीयदर्शनस्य विविधाः सम्प्रदायाः। भारतीयदर्शनस्य इतिहासलेखकैः सर्वाणि भारतीयदर्शनानि आस्तिक नास्तिक नाम्ना द्वयोः वर्गयोः विभक्तानि। वेदानां प्रामाण्यं यैः दर्शनैः स्वीकृतं तानि आस्तिकानि, अप्राणि च नास्तिकानि। विदुषाम् इदमपि मतं यद् आस्तिक नास्तिक स्थाने वैदिक अवैदिक पदं प्रयोक्तव्यम्। अवैदिकेषु परिगणितानि दर्शनानि सन्ति चार्वाक, बौद्ध, जैनदर्शनानि। आदौ तत्र चार्वाकदर्शनम् आयाति।
चार्वाक दर्शनम। अवैदिक दर्शनेषु प्रथमम् आयाति चार्वाक दर्शनम। चारुवाक चार्वाकः अस्यां व्युत्पत्तौ कारणमिदं यद् दर्शनस्य अस्य दृष्टिः सर्वसाधारणजनानां कृते रोचते, तथा च चर्ववक्षणे धातूनापि पदस्य अस्य निष्पत्तिर्जायते। किमपि भवेत् इति तु निश्चितमेव यत् चार्वाकपदस्य अनेन दर्शनेन सह अविच्छिन्नः सम्बन्धः। चार्वाकस्य अन्यानि नामानि। एतदेव लोकायतं कथ्यते। लोके आयतं विस्तृतं लोकायतं। दर्शनमिदं भौतिकवादी मन्यते। यथा च व्यङ्ग्यरूपेण यावत् जीवेत् सुखं जीवेत् ऋणं कृत्वा घृतं पिबेत् अस्य उद्देश्यं कथ्यते। वादेषु इमे वैतण्डिकत्वम् आश्रयन्ति, न स्वपक्षस्थापनम्। अतः लोकायतिका वैतण्डिका इत्यपि कथ्यते। न हि लोकायते किञ्चित् कर्तव्यमुपदिश्यते, वैतण्डिक कथेवासौ न पुनः कश्चित् आगमः। चार्वाक दर्शन साहित्यम। चार्वाक सिद्धान्तानां कृते मूलग्रन्थो नोपलभ्यते, परं यत्र तत्र दर्शनग्रन्थेषु चार्वाक मत चर्चा मिलति। अस्य आद्यः आचार्य बृहस्पतिः श्रूयते। स्वतंत्र ग्रन्थाभावेपि प्राचीन विभिन्नेषु ग्रन्थेषु अस्य सिद्धान्तानां नाम्नश्चोल्लेखः प्राप्यते। यथा हरिभद्रसूरेः षड्दर्शनसमुच्चये संक्षिप्तरूपेण, तथा च माधवाचार्यस्य सर्वदर्शनसंग्रहे विस्तरेण दर्शनस्य अस्य स्वतन्त्ररूपेण उल्लेखः प्राप्यते। कौटिल्यस्य अर्थशास्त्रे लोकायतस्य गणना सांख्ययोगाभ्यां सह कृता वर्तते। सांख्यं योगो लोकायतं चेत्यान्वीक्षिकी। महाभाष्ये लोकायतिक सूत्रेषु भागुरी टीकाया उल्लेखो मिलति। वर्णिका भागुरी लोकायतस्य। बौद्धविदुषा शान्तरक्षितेन स्वकीय तत्वसंग्रह अभिधेय ग्रन्थे पुरंदर नामकस्य विचारकस्य चर्चा कृता, यो हि अनुमान प्रमाणं नांगीकरोति, अतः सुशिक्षितः चार्वाक इत्यनुमीयते। तत्त्वानि पृथ्वी अप तेजो वायुरिति तत्त्वानि। एतेषां पृथिव्यादीनां समूहः एव शरीरेन्द्रियविषयः कथ्यते। तत्समुदाय शरीरेन्द्रियविषयसंज्ञा। तेभ्यश्चैतन्यं। चैतन्यविशिष्टः कायापुरुषः। काम एव एकः पुरुषार्थः। मरणम् एव अपवर्गः। दण्डनीतिरेव विद्या। लौकिको मार्गो अनुसर्तव्यः। प्रत्यक्ष प्रमाणम्। चार्वाकानां मते प्रत्यक्षमेव प्रमाणम्। प्रमाणान्तराणि तैर्न स्वीक्रियन्ते। इन्द्रियार्थसन्निकर्षोत्पन्नं ज्ञानं हि तेषां प्रत्यक्षं। शरीरादि व्यतिरिक्तस्य आत्मनः परमात्मनः सत्ता तैर्नाङ्गीक्रियते, यतो हि प्रत्यक्ष प्रमाणेन तेषां सिद्धिर्न भवति। अनुमान प्रत्याख्यानम्। अनुमान प्रमाणं निराकुर्वता चार्वाकेण उक्तम्। अनुमान प्रमाणे व्याप्तिर्भवति, यतो हि साहचर्य नियमो व्याप्ति। साहचर्य संबंधो व्याप्य व्यापकयोर्मध्ये कथं निश्चितं भवितुमर्हति, यतो हि साहचर्यस्तु आकस्मिकमपि भवति। अपि च यत्र धूमस्तत्र वह्निः अस्यां व्याप्तौ सार्वकालिकतायाः सार्वभौमिकतायाः अपि अभावो विद्यते, यतो हि परीक्षकेण न सर्वेषु कालेषु नापि च समस्तेषु देशेषु वह्नेः परीक्षणं कृतम्। अतीत अनागत विषये तु किमपि वक्तुमेव न शक्यते। संसारे अस्मिन् अनेका वह्नयः असंख्याश्च धूमाः सन्ति, आसन्, भविष्यन्ति च। तेषां साहचर्यं शाश्वतमिति कः कथयितुं शक्नोति। अनुमानविषये अन्यापि तर्का निरस्ता चार्वाकेण। तेषां मते अनुमान प्रमाणं संशयग्रस्तम्, अतः न स्वीकरणीयम्। शब्द प्रमाणमपि ते न स्वीकुर्वन्ति। शब्द प्रमाण प्रत्याख्यानं कुर्वन्ति ते। शब्द प्रमाण प्रत्याख्यानम्। शब्द प्रमाण विषये तैरुक्तं, यतो हि शब्द प्रमाणं वस्तुतः अनुमान प्रमाणं प्रमाणीकरोति। परं यदा अनुमानं निरस्तं तदा शब्दस्य किमस्ति अस्तित्वम्। आप्ता यदि प्रत्यक्ष विषयीभूतं ज्ञानं कथयन्ति तत्तु प्रत्यक्षेणैव सिद्धम्। ईश्वर तत्त्वमपि तैः न स्वीक्रियते। ईश्वर तत्व प्रत्याख्यान विषये ते कथयन्ति। ईश्वर तत्व प्रत्याख्यानम्। चार्वाकानां मते ईश्वरस्य कापि सत्ता नास्ति। ईश्वरवादिनः ईश्वरसत्ताम् अनुमान प्रमाणेन उपपादयन्ति। अनुमानश्च तैः निराकृतमेव। परं सुशिक्षितः चार्वाकः समाजव्यवस्थां न निराकरोति। तैर्नियमा निर्दिष्टा। तेषां मते निग्रहकर्ता राजा एव ईश्वरः। अदृष्टे परलोके तेषाम् आस्था नास्ति। बुद्धिमन्तः परलोकं न विश्वसन्ति।
जैनदर्शनं नास्तिकेषु दर्शनेषु द्वितीयं दर्शनं वर्तते जैनदर्शनं। साम्प्रतं जैनदर्शनं विचारयिष्यामः। जैनदर्शनं बौद्धदर्शनात् पूर्वतरं जिनेन प्रचारितं दर्शनं जैनदर्शनं। रागद्वेषादिरिपूणां विजयकरणात् जिन् इत्युपाधिः। जैनसिद्धान्तप्रचारकः तीर्थङ्करः कथ्यन्ते। तीर्थं करोति इति तीर्थङ्करः शरणागतानां प्राणिनाम् उद्धर्ता। जैनधर्मे 24 संख्यका तीर्थङ्करः मन्यन्ते। तत्र आदिमः खलु ऋषभदेवः, अन्तिमश्च महावीरः। भगवान् पार्श्वनाथः महावीरात् पूर्वतनः। पार्श्वनाथ महाभागेन अहिंसा, सत्य, अस्तेय, अपरिग्रह इमे 4 महाव्रता समुद्दिष्टा। भगवता महावीरेण तत्र ब्रह्मचर्यम् अपि अपरिहार्यत्वेन निर्दिष्टम्। दिगंबर श्वेतांबर नामना संप्रदायद्वयं जैनधर्मस्य। दिगंबर साधूनां तपश्चर्या कठिना, तदपेक्षया श्वेतांबराणां शिथिला। दिगंबराणां मते भगवान् महावीरो दिगंबर आसीत्। श्वेतांबर परंपरानुसारं लोकमर्यादाम् अनुसरता जैनमुनिना वस्त्राणि धारणीयानि। अन्येपि अनेका वैचारिका मतभेदा द्वयोः संप्रदाययोः। जैनदार्शनिकः दिगंबर संप्रदायस्य आचार्यपरम्परायां कुन्दाचार्यः लब्धख्यातयः। आचार्येण अनेन प्राकृतभाषायां बहवो दार्शनिक धार्मिक ग्रन्थाः विरचिता। एभिः रचिता 84 ग्रन्थास्तु प्राकृतभाषायामेव। अस्य 4 ग्रन्थाः जैनागमस्य आधारभूताः। ते च सन्ति नियमसारः, पञ्चास्तिक्कायसारः, समयसारः, प्रवनसारश्च। उमास्वातिः बौद्धदर्शने यथा वसुबन्धु समेषाम् आदरास्पदं तथैव अयमपि जैनदर्शने महता आदरेण स्मर्यते। अनेन तत्त्वार्थ अधिगमः नामधेयो ग्रन्थो विरचितः। ग्रन्थोऽयं संस्कृतभाषायाम् अस्ति। जैनदार्शनिकेषु आद्योऽयं येन प्राकृतभाषास्थाने संस्कृतभाषा अङ्गीकृता। उभयोः सम्प्रदाययोः लब्धादरः आचार्यो अयं। समन्तभद्रः अयमपि सर्वमान्य आचार्य। एष आचार्य महान् दार्शनिकः कविश्च आसीत्। अमुना विरचितः आत्ममीमांसा प्रथमो ग्रन्थः। अस्यैव ग्रन्थस्य देवागमस्तोत्रापरं नाम। अस्य अन्या ग्रन्थाः सन्ति युक्ति अनुशासनं, स्वयंभूस्तोत्रं, जिनस्तुतिशतकं, रत्नकरण्डक श्रावकाचारः, जीवसिद्धिः, तत्त्वानुसन्धानं, गन्धहस्तिभाष्यञ्च। सिद्धसेनदिवाकरः जैनन्यायस्य सुविख्यातः आचार्योऽयं श्वेतांबर संप्रदायम् अनुसरति। न्यायावतारः, सन्मतितर्कः, तत्त्वार्थटीका, कल्याणमन्दिरस्तोत्रं चेति 4 ग्रन्थाः प्रथिता अस्य। अनेन लिखितानां ग्रन्थानां संख्या 21 परिगण्यते। हरिभद्रसूरिः एभिः जैनदर्शनमादाय संस्कृतभाषायां प्राकृतभाषायां च अनेके ग्रन्थाः विरचिता। तेषु षड्दर्शनसमुच्चयः, अनेकान्तजयपताका ख्यातौ ग्रन्थौ। अन्ये च सन्ति 10 वैकालिक निर्युक्ति टीका, न्यायप्रवेशसूत्रं, न्यायावतारवृत्तिश्च। अकलङ्कदेवः अनेन विदुषा तत्त्वार्थसूत्रमादाय राजवार्तिकाभिधेयो अति महत्वपूर्णो ग्रन्थो विरचितः। अष्टशती नामनि आप्तमीमांसाया व्याख्या, लघीयस्त्रयः, न्यायविनिश्चयः, प्रमाणसंग्रहश्च महत्वपूर्णा ग्रन्था। अन्येपि सन्ति बहवो विद्वांसो जैनदर्शनस्य। तेषु विद्यानन्दः, प्रभाचन्द्रः, हेमचन्द्रः, वादिराजसूरी, देवसूरी, मल्लिसेनसूरी, गुरुरत्नमहाभागः, यशोविजयसूरी प्रभृतयः प्रधानतमः। ज्ञानं प्रत्यक्षं परोक्षं चेति ज्ञानं द्विविधम्। आत्मसापेक्षज्ञानमेव प्रत्यक्षम्, आत्मेतर इन्द्रियादिसापेक्षं ज्ञानं च परोक्षम्। आदौ तावत् शादवादः। जैनदर्शनस्य प्रधानवादोऽयं। पदार्थाः अनेक धर्माणो भवन्ति। साधारणजनैः पदार्थस्य आंशिकं ज्ञानं गृह्यते। तज्ज्ञानं नैशब्देन उच्यते। उक्तञ्च नीयते परिच्छिद्यते एकदेशविशिष्टो अर्थः अनेन इति स नयः।
जैनदर्शने पदार्थयाथातथ्यबोधनाय सप्तभङ्गिन्यायोऽपि प्रसिद्धः खलु। कथितञ्च कुन्दकुन्दाचार्येण स्यादस्ति नास्ति उभयवक्तव्यं पुनश्च तत् त्रितयं द्रव्यं खलु सप्तभङ्गम् आदेशवशेन सम्भवति। जैनतत्त्वानां ज्ञानं जैनानां तत्त्वं हि अनन्तधर्मात्मकं। कस्यचित् पुरुषस्य स्वरूपज्ञानाय न केवलं सत्यात्मका धर्मा एव अपेक्षन्ते अपितु तद् निषेधात्मका धर्मा अपि। जैनदर्शने सत्, द्रव्यं, जीवः, पुद्गलः, आकाशः, कालः, धर्मः, अधर्मः, मोक्षश्चेति तत्त्वरूपेण निरूपिता। निष्कर्षरूपेण कथयितुं शक्यते यत् जैनदर्शनं बहुत्ववादप्रतिपादकं। यतो हि दर्शनमिदं सृष्टिमूले अनेक तत्त्वानि स्वीकरोति। वास्तववादो अस्य मुख्यः सिद्धान्तः। वादेऽस्मिन् बाह्य अन्तर इन्द्रियैः अनुभूयमानस्य संसारस्य अस्तित्वं वास्तविकरूपेण अङ्गीक्रियते। अहिंसात्र परं धर्मत्वेन प्रतिपादिता। समेषामपि जीवानां रक्षार्थम् अहिंसा अपरिहार्या। अनेकान्तवादोऽपि जैनधर्मस्य मान्यराद्धान्तः। पदार्थानां मिथः सम्बन्धज्ञानं विना सम्यक् ज्ञानं न भवति। तद्यथा एको भावः सर्वथा येन दृष्टः, सर्वभावः सर्वथा तेन दृष्टः, सर्वे भावाः सर्वथा येन दृष्टः, एको भावः सर्वथा तेन दृष्टः। जैनदर्शने ईश्वरस्य सत्ता नैव स्वीकृता। यदा आत्मा तपस्साधनया अर्हतपदं प्राप्नोति तदा ईश्वरत्वम् ईश्वरवत् श्रद्धास्पदो भवति। नास्तिकदर्शनेषु तृतीयस्थाने आयाति बौद्धदर्शनं। साम्प्रतं बौद्धदर्शनस्य चर्चां कुर्मः। बौद्धदर्शनं बौद्धनिकायेषु जैनानाम् अन्तिमतीर्थङ्करस्य भगवतः महावीरस्य निघण्टनाटपुत्ररूपेण सङ्केतो मिलति। परं जैनग्रन्थेषु बौद्धविषयकः कोऽपि उल्लेखो नैव प्राप्यते। अतः बौद्धदर्शनं जैनदर्शनात् उत्तरकालिकमिति विदुषां मतं। बौद्धधर्मस्य प्रवर्तको भगवान् गौतमबुद्धः। बुद्धस्य जन्म, बोधिप्राप्ति, निर्वाणप्राप्तिश्च एतास्तिस्रोऽपि घटना वैशाखपूर्णिमायामेव घटितः। अतएव वैशाखीपूर्णिमा बौद्धधर्मे अतिमहत्त्वपूर्णा पुण्यतमा च मता। बौद्धानां साहित्यं भगवतो बुद्धस्य उपदेशा मौखिका आसन्। तेषां भाषा मागधी आसीत्। बुद्धस्य निर्वाण अनन्तरं काले काले आयोजितासु सङ्गीतिषु तेषाम् उपदेशानां सङ्कलनं जातं। तत्र त्रिपिटकं महत्त्वपूर्णं। तेषां नामानि सुत्तपिटकं, विनयपिटकम्, अभिधम्मपिटकञ्चेति। सुत्तपिटकं सुत्तपिटके पञ्चनिकायाः ते च सन्ति। दीर्घनिकायः, मध्यमनिकायः, संयुत्तनिकायः, अङ्गुत्तरनिकायः, खुद्दकनिकायश्चेति। विनयपिटकं बौद्धानाम् आचारशास्त्रमिदं। विनयपिटकस्य त्रीणि अङ्गानि सुत्तविभङ्गः, पातिमोक्षो वा खन्दकः, परिवारश्चेति। अभिधम्मपिटकं बौद्धदार्शनिकसिद्धान्तानां विशदनिरूपणम् अस्य अनुपमं वैशिष्ट्यं। सप्तग्रन्था अभिधम्मपिटकान्तर्गते तद्यथा पुङ्गलपञ्जति, धातुकथा, धम्मसङ्गणि, विभङ्ग, पट्ठानप्रकरण, कथावत् यमकश्चेति। अनुपिटक नाम्नापि केचन ग्रन्था बौद्धदर्शनस्य। उक्तं सर्वमपि पिटकसाहित्यं पालिभाषायाम् अस्ति। बौद्धानाम् आचारमीमांसा बौद्धदर्शने तर्का न बहुमानिता, अपि तु सरलतया आचारमार्गप्रदर्शनेन अस्मात् क्लेशबहुलसंसारात् मुक्तिरेव बुद्धस्य उद्देश्यं। बौद्धानां नये सत्यचतुष्टयं बहुमतम्। एतदेव आर्यसत्यमपि कथ्यते। ते च सन्ति दुःखं, दुःखसमुदयः, दुःखनिरोधः, दुःखनिरोधगामिनी प्रतिपदा च। आर्यसत्येषु प्रथमम् अस्ति दुःखम्। इदं सत्यं जगति सर्वैरेव अनुभूयते एव। दुःखस्य अपलापः कर्तुं न शक्य। महर्षिणा पतञ्जलिनापि उक्तं परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः। वस्तुतस्तु
समेषामपि दर्शनानां दुःखनिवृत्तिरेव प्रधानोद्देश्यम्। दुःखसमुदयः दुःखकारणं, दुःखस्य न किञ्चित् एकमेव कारणम् अपि तु कारणपरम्परा तत्र। यदि कारणं न स्यात् तदा कार्यमपि न भवेत् इति विचार्य बौद्धमते कारणकार्यशृङ्खलैका निर्मिता। सा च 12 निदाननाम्ना जायते। 12 निदानानि सन्ति: जरामरण, जाति, भव, उपादान, तृष्णा, वेदना, स्पर्श, षडानयन, नाम रूप, विज्ञान, संस्कार, अविद्या, अभिधेयानि। पूर्वं प्रति परस्य कारणता स्वीकृते सति अविद्या एव अखिलस्य दुःखस्य कारणम्। अविद्यावशादेव जीव अस्मिन् संसारचक्रे दिवानिशं परिभ्रमति। इमानि 12 निदानानि प्रतीत्य समुत्पाद अथवा पटिच्चा समुत्पाद नाम्नापि प्रथिता। दुःखनिरोधः, दुःखनिरोधः तृतीयम् आर्यसत्यम्। 12 निदानानि दुःखस्य हेतुभूतानि। अस्या दुःखपरम्परायाः समाप्तिरेव निरोधः, निर्वाणमपि अपरा संज्ञा अस्य। दुःखनिरोधगामिनी प्रतिपदा। दुःखनिरोधगामिनी प्रतिपदा अत्र भगवता बुद्धेन आष्टाङ्गिकमार्गो अङ्गीकृतः। तच्च वर्तते सम्यक् दृष्टि, सम्यक् संकल्पः, सम्यक् वाक्, सम्यक् कर्मान्त, सम्यक् आजीव, सम्यक् व्यायाम, सम्यक् स्मृति, सम्यक् समाधिश्च। बौद्धदर्शनस्य भेदः। बौद्धधर्मस्य 4 विभागा दृष्टिपथम् आयान्ति। तेषां नामानि सन्ति वैभाषिक, सौत्रान्तिक, योगाचार, माध्यमिकः। एतदपि अत्र अवधेयं यत् योगाचारः विज्ञानवादनाम्ना तथा च माध्यमिक शून्यवादनाम्ना अपि विद्वत्समाजे जायेते। वैभाषिक संप्रदायः। तत्र वैभाषिकः सर्वास्तित्ववादिनः कथ्यन्ते। महाविभाषा अभिधेयं ग्रन्थं मूलग्रन्थरूपेण स्वीकुर्वन्ति। अतः वैभाषिका इति संज्ञा एतेषां। वैभाषिकाणां सम्बन्धो हीनयानेन सह वर्तते। सम्प्रदायोऽयं संसार निर्वाण उभयोरपि सत्यताम् अङ्गीकरोति। इमे बाह्यार्थ प्रत्यक्षवादं स्वीकुर्वन्ति। सौत्रान्तिक संप्रदायः। एतेषां कृते सुत्तपिटकं स्वतः प्रमाणरूपेण मानितो वर्तते। अभिधम्मकोशश्च परतः प्रमाणम्। एषां नये संसारसत्यं निर्वाणश्च असत्यं। वाददृष्ट्या सौत्रान्तिकानां वादो विद्यते बाह्यार्थ अनुमेयवादः, योगाचारो विज्ञानवादो वा। यतो हि संप्रदायोऽयं चित्तं विज्ञानमेव वा सत्तारूपेण मनुते, अतः विज्ञानवादः अपरा संज्ञा अस्य। विज्ञानवादिनो हि संसारस्य असत्यतां निर्वाणस्य सत्यतां स्वीकुर्वन्ति। माध्यमिक संप्रदायः। भगवता बुद्धेन स्वकीयजीवने मध्यममार्गो अवलम्बितः। अयमेव मध्यममार्गः विद्वत्सु माध्यमिक आख्यया प्रथितः। माध्यमिक मार्गसिद्धान्तानां प्रतिपादनात् अस्य दार्शनिकसिद्धान्तस्य माध्यमिक संज्ञा। इमे शून्यवादपदेन व्यव्रियन्ते। येषां शून्यम् अभावार्थको न, अभावो हि सापेक्षत्वात् भावं निर्दिशति। येषां शून्यपदं निरपेक्षं सत् परं तत्त्वम् अवगमयति। शून्यवादिनः संसार निर्वाणयो उभयोरपि असत्यतां मन्वते। बौद्ध संप्रदाये वैभाषिक साहित्यं। वैभाषिक संप्रदायस्य कात्यायनी पुत्रेण विरचितः अभिधर्मप्रस्थानशास्त्रं मान्यो ग्रन्थः। विपुलकायोऽयं ग्रन्थः चीनी भाषायां वेन चांग महाभागेन अनूदितः। संस्कृत भाषायाम् इदानीं ग्रन्थोऽयं नोपलभ्यते। अस्योपरि अभिधर्म विभाषाशास्त्र अभिधेयस्य विशदस्य ग्रन्थस्य रचना जाता। अयमपि चीनी भाषायां तिब्बती भाषायां च मिलति, न संस्कृत भाषायां। परम प्रतिभाशालिनो वसुबन्धु महोदयस्य अभिधम्म कोशाख्यः संदर्भः विशिष्ट स्थानं धत्ते वैभाषिक साहित्ये। ग्रन्थम् अमुम् आदाय नैकाः टीकाः लिखिता। टीकासु प्रथिता विद्यन्ते स्थिरमतेः तत्त्वार्थाख्या, दिग्नागस्य मर्मप्रदीप अभिधेया, यशोमित्रस्य स्फुटार्था, संगभद्रेण वसुबन्धोः सिद्धान्तानां खण्डयितुं 7 लक्ष श्लोकात्मकः कोशकर्काभिधेयो
ग्रंथो विरचितः। सौत्रांतिक साहित्ये कुमारलातः, श्रीलातः, धर्मत्रातः, बुद्धदेवः इमे चत्वारो विशिष्टा आचार्याः। कुमारलातः सौत्रांतिक सिद्धान्तानाम् आदिमः संस्थापकः। अस्य एका रचना विद्यते, कल्पना मंडतिका। कुमारलात शिष्येण श्रीलात महाभागेन विरचितं विभाषाशास्त्रं नाद्य उपलभ्यते। योगाचार साहित्यं मैत्रेयनाथ महाभागः मतस्य अस्य प्रवर्तका इति विदुषां मतं। मध्यान्त विभागाख्यो गद्य पद्य युक्तो ग्रंथः अमुना निबद्धः है। अन्येपि चत्वारः प्रबन्धाः प्रख्याता मैत्रेयनाथस्य, तद्यथा अभिसमयालङ्कारः, प्रज्ञापारमितोपदेशशास्त्रं, सूत्रालङ्कारः, महायान उत्तरतन्त्रं, धर्मता विभागः। बौद्ध संप्रदाये योगाचार साहित्यम्। असंगः अयं वसुबन्धोर अग्रजः। अनेन विरचिताः प्रसिद्धाः ग्रन्थाः सन्ति महायान संपरिग्रह, महायान अभिधर्म संगीत शास्त्रम, योगाचार भूमिशास्त्रम, अभिसमयालंकार टीका, वज्रछेदिका च। वसुबन्धुना विज्ञप्ति मात्रता सिद्धिराख्या 30 कारिकाभिर्निबद्धः पाण्डित्यपूर्ण लघुकायो ग्रन्थो लिखितः। ग्रन्थोऽयं फ्रेंच विदुषा डॉक्टर लेवी वर्येण त्रिंशिका नामना फ्रेंच अनुवादेन सह संस्कृतभाषायामपि प्रकाशितः। दिग्नागः बौद्धन्यायस्य सुप्रसिद्धोऽयं विद्वान्। अनेन विदुषा प्रमाणसमुच्चयः, प्रमाणसमुच्चयवृत्ति, न्यायप्रवेशः, हेतुचक्रडमरु, प्रमाणशास्त्रम्, आलम्बनपरीक्षा, तस्य वृत्तिश्च 6 ग्रन्थाः प्रणीताः। धर्मकीर्ति अस्य प्रमाणवार्तिक न्यायबिन्दु ग्रन्थद्वयं सुप्रथितम्। अन्येपि 5 ग्रन्थाः धर्मकीर्तेः, हेतुबिन्दु, प्रमाणनिश्चय, वादन्याय, संबंधपरीक्षा, संतानान्तरसिद्धिश्च। अन्य विद्वत्सु स्थिरमति धर्मपालो उभावपि विश्रुतौ विद्वांसौ योगाचार संप्रदायस्य। माध्यमिक साहित्यम् अस्य सिद्धान्तस्य नागार्जुनः प्रथम आचार्यः। अनेन लिखितो ग्रन्थो विद्यते माध्यमिक शास्त्रम्। कारिकासु निबद्धोऽयं ग्रन्थः शून्यवादस्य प्रतिष्ठापकः। विदुषामुना विरचिताः कृतयः सन्ति युक्तिषष्टिका, शून्यतासप्तति, विग्रहव्यावर्तने, प्रज्ञापारमिताशास्त्रम्। एवमेव आर्यदेवः, स्थविरबुद्धपालितः, भावविवेकः, चन्द्रकेति, शान्तरक्षितः प्रथिता विद्वांसः माध्यमिक साहित्यस्य। ज्ञानं बौद्धमतानुसार ज्ञानं द्विविधं, यथार्थम् अयथार्थं च। यथार्थं ज्ञानं हि सम्यक् ज्ञानम्। उक्तं च धर्मोत्तरमहाभागेन सम्यक् ज्ञानपूर्विका सर्वपुरुषार्थसिद्धि। प्रमाणं बौद्धनये प्रमाणद्वयमङ्गीकृतं, प्रत्यक्षम् अनुमानं च। दिग्नागवर्येण लिखितं प्रत्यक्षम् अनुमानं च प्रमाणं हि द्विलक्षणं। प्रमेयं तत्र प्रयोगार्थं न प्रमाणान्तरं भवेत्। प्रत्यक्ष प्रमाणस्य परिभाषां कुर्वता प्रमाणसमुच्चये कथितं प्रत्यक्षं कल्पनापौढं नाम जात्यादिसंयुतम्, अर्थात् नाम जात्यादिरहितम् अभ्रान्तं ज्ञानं प्रत्यक्षम्। अनुमानमपि द्विविधं, स्वार्थानुमानं, परार्थानुमानं च। अपोह सिद्धान्तः अपोह विशिष्टः सिद्धान्तः बौद्धानाम्। अन्यानि दर्शनानि खण्डयितुम् अस्य सिद्धान्तस्य प्रयोगो बौद्धैः क्रियते। अपोहस्य तात्पर्यं विद्यते यद् अपोहेन अन्यवस्तुभिः सहैव प्रस्तुतस्य वस्तुनो अपि बोधो जायते। व्याख्यानस्य निष्कर्षः निष्कर्षरूपेण कथयितुं शक्यते यत् सर्वेषामेव दर्शनानां तानि वैदिकानि स्युः अवैदिकानि वा, सर्वेषां प्रवृत्ति लौकिकानां जनानां सर्वविध दुःखनिवृत्तये एव जाता स्वस्वमन्तव्यानुसारं। यदि कश्चित् तदनुरूपम् आचरेत् तर्हि दुःखानाम् अभावस्तु स्यादेव। अवैदिकदर्शनानां सामान्यः परिचयः दत्तः। साहित्यमपि एतेषां दर्शनानां विपुलं यत् प्रतिपादयति लौकिकं पारलौकिकं वा दुःखं दूरीकर्तुं यस्य वर्णनम् अद्य अस्माभिः कृतमेव। अग्रिमे व्याख्याने वैदिकदर्शनानां
परिचयं कुर्मः। अस्तु, सर्वेभ्यो नमः।